कदम्बं चानल्के स्वागतं ना पेरु नागलुसि सूर्यनमस्कारस्तोत्रम् ध्यायेऽहं कमलद्वयान्वितकरं सप्ताश्वयुक्ते रथे तिष्ठन्तं सनकादिभिर्मुनि वरै श्रीमातराधैर्युतं चायोषा परपद्मिनि त्रिनृभिः भार्याभिराराधितं अज्ञानान्दतमोपहं हृदिभजे श्रीसूर्यनारायणं हंसाय भुवनध्वां ताध्वंसाय मिततेजसे हंसवाहनरूपाय भास्कराय नमो नमः वेदाङ्गाय पतङ्गाय विहङ्गारूढमूर्तये हरिद्वर्णतुरङ्गाय भास्कराय नमो नमः भुक्ति मुक्ति दारिद्र्य चक्तारिद्र्यनाशा भास्कराय नमो नमः नम लोकाक्रकाय लोका सर्वोक चुषे भास्कराय नमो नमः सलोक प्रकाशाय सप्त सप्तिरथा चवीप प्रकाशाय भास्कराय नमो नमः मार्ताण्डाय द्युमणये भानवे चित्रभानवे प्रभाकराय मित्राय भास्कराय नमो नमः नमस्ते कमलानाथ नमस्ते कमलप्रिया नमः कमलहस्ताय भास्कराय नमो नमः नमस्ते ब्रह्मरूपाय नमस्ते विष्णुरूपिणे नमस्ते रुद्ररूपाय भास्कराय नमो नमः सत्यज्ञानस्वरूपाय सहस्रकिरणाय च गीर्वाणभीतिनाशाय भास्कराय नमो नमः सर्वदुःखोपशान्ताय सर्वपापहराय च सर्वव्याधिविनाशाय भास्कराय नमो नमः सहस्रपत्रनेत्राय सहस्राक्षस्तुताय च सहस्रनामध्येयाय भास्कराय नमो नमः नित्याय निरवज्ञाय निर्मलज्ञानमूर्तये निगमार्धप्रकाशाय भास्कराय नमो नमः आदिमज्जान्तशून्याय वेदवेदान्तवेदिने नादबिन्दुस्वरूपाय भास्कराय नमो नमः निर्मलज्ञानरूपाय रम्यतेजस्वरूपिणे ब्रह्मतेजस्वरूपाय भास्कराय नमो नमः नित्यज्ञानाय सत्याय निर्मलज्ञानमूर्तये निगमार्थप्रकाशाय भास्कराय नमो नमः कुष्टुव्याधिविनाशाय दुष्टव्याधिहराय च इष्टार्धदायिने तस्मै भास्कराय नमो नमः भवरोगैकवैद्याय सर्वरोगापहारिणे एकनेत्रस्वरूपाय भास्कराय नमो नमः दारिद्र्यदोषनाशाय घोरपापहराय च दुष्टशिक्षणधुर्याय भास्कराय नमो नमः होमानुष्ठानरूपेण कालमृत्युहराय च हिरण्यवर्णदेहाय भास्कराय नमो नमः सर्वसम्पत्प्रदात्रे च सर्वदुःखविनाशिने सर्वोपद्रवनाशाय भास्कराय नमो नमः नमो धर्मनिदानाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षरूपाय भास्कराय नमो नमः सर्वलोकैकपूर्णाय कालकर्मासुहारिणे नमः पुण्यस्वरूपाय भास्कराय नमो नमः द्वन्द्व्याधिविनाशाय सर्वदुःखविनाशिने नमस्तापत्रयज्ञाय ಭಾಸ್ಕರಾಯ ನಮೋ ನಮಃ ಕಾಳೂಪಾಯ ಕಳ್ಯಾಣಮೂರ್ತಿಯೈ ಕಾರಣಾ ಚದ್ಯಾೈ ಭಯಹಂತ್ರೀ ಚಾಸ್ಕರಾ ನಮೋ ನಮಃ ಇೀಸೌರಪುರಾಣೇ ಶ್ರೀ ಸೂರ್ಯನಮಸ್ಕಾರಸ್ತೋತ್ರ ಸಂಪೂರ್ಣ ಧನ್ಯವಾದ